নমস্কার, পূজা পদ্ধতি ক্রিয়াকর্ম চ্যানেলের সকল দর্শকবৃন্দদের স্বাগত জানিয়ে শুরু করছি আজকের এক বিশেষ কবচ পাঠ, যে কবচ পাঠে আপনার শরীর বজ্রের ন্যায় দৃঢ় হবে, কোনো বিপদ আপদ আপনার ধারে পাশে আসতে পারবে না, কোনো নেগেটিভ শক্তি আপনার ধারে পাশে আসতে পারবে না। শরীর সর্বদা শ্রী বিষ্ণু পঞ্জর কবচের দ্বারা সুরক্ষিত থাকবে। রোগ ভোগ শোক দুঃখ দারিদ্র অর্থকষ্ট এবং জীবনে বাধা বিপত্তি দূর হয়ে যাবে নিত্য যদি পাঠ করতে পারেন এই শ্রী বিষ্ণু পঞ্জর কবচ। প্রত্যহ সকালে যে কোনো কর্মে বেরোবার আগে পাঠ করে বেরোন, আপনার কোনো চিন্তা থাকবে না। তো শুরু করছি শ্রী বিষ্ণু পঞ্জর কবচম। অথ শ্রী বিষ্ণু পঞ্জর কবচম। ওম অস্য শ্রী বিষ্ণু পঞ্জর শ্রোতমন্ত্রস্য নারদঋষি অনুষ্ঠুপ শ্রী বিষ্ণু পরমাত্মা দেবতা অহং বীজং সোহং শক্তি ওং হ্रीं কিলকং মম সর্বদেহরক্ষণার্থং জপে বিনিয়োগः। শিরসি নারদঋষয় নমঃ, মুখে অনুষ্ঠুপ ছন্দসে নমঃ, হৃদয়ে শ্রীবিষ্ণু পরমাত্মা দেবতা वै নমঃ, গুজ্জে অহং বীজা वै নমঃ, পাদয়ো সোহং শক্তে নমঃ, পাদাগ্রে ওং হ্रीं কিলকায় নমঃ। ওং ঢাং ভ্রীং হ্রৌং হ্র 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 ইতি মন্ত্রম ওং করন্নাশম। ॐ रां विष्टाभ्यं नमः, ह्रीं तर्जनीभ्यं नमः, ह्रूं मध्यमाभ्यं नमः, ॐ ह्रौं अनामिकाभ्यं नमः, ह्रौं कनिष्ठाभ्यं नमः, ह्रा करतलविष्टाभ्यं अस्त्राय नमः। अथो अङ्गन्यासम्। ॐ ह्रां हृदय नमः, ह्रीं शिरसि स्वाहा, ह्रूं शिखाभूषट्, ॐ ह्रौं कवचाय हुं, ॐ ह्रां नेत्रत्रयाभूषट्, ॐ ह्रास्त्राय फट्, ॐ ऐं नारायणाय नमः। परं परास्मात् प्रकीर्तिरणादिमेकं निविष्टं बहुधा गुहयं सर्वालयं सर्वाचरस्थं नमामि विष्णु जगन्नाथम्। ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणम् उग्रतेजमहाबीर्जं सर्वशत्रुनिकन्तनं त्रिपुरं दहमानस्य हरस्य ब्रह्मो न उदितं तदोहं सम्प्रवक्ष्यामि आत्तरक्षां करं दिनं। पादं रक्षतु गोविन्द जङ्घे चैव त्रिविक्रमम् उरुमे केशवौ पातु कोटिं चैव जनार्दनं नाभिं चैव वच्युतौ पातु गुज्झं चैव तु वामनः उदरं पद्मनाभश्च पृष्ठं चैव तु माधवम् वामपार्श्वं तथा विष्णु दक्षिणं मधुसूदनं बाहू च वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराह कृष्णं च मुखमण्डलं माधवं कर्णमूले तु ऋषिकेशश्च नासिके नेत्रनारायणरक्षे ललाटं गरुडध्वज कपलो केशवौ रक्षेत् वैकुण्ठौ सर्वतो दिशं श्रीवत्साङ्कश्च सर्वेश अङ्गानां रक्षको भवेत्। पूर्वासं पुण्डरीकाक्षं अग्नेयं श्रीधरोस्तथा दक्षिणे नारसिंहश्च नैऋतं माधवतौ पुरुषोत्तमवारुणं वायव्यं च जनार्दनं गदाधरस्तु कौमारं वैशानं पातु केशवम् आकाशे च गदा पातु पाताले च सुदर्शनं सन्नगन्धत्त सर्वगात्रेषु प्रविष्ट विष्णुपञ्जरः विष्णुपञ्जराविष्ट अहं विचरामि महीतले राजद्वारे पथे घोरे संग्रामे शत्रुसङ्कटे नदीषु चरणे चैव चोरव्याघ्रभयेषु च डाकिनी प्रेतभूतेषु भयं कापि न जायते। रक्ष रक्ष महादेव रक्ष रक्ष जनेश्वर रक्षन्तु देवता सर्वा ब्रह्मा विष्णु महेश्वरा। जले रक्षतु वराहो स्थले रक्षतु वामनम् अटव्यं नारसिंहश्च सर्वतो पातु केशवं दिव्यं रक्षतु मा सूर्यै रात्रौ रक्षतु चन्द्रमा पन्थानां दुर्गमं रक्षि सर्वमेवं जनार्दनं रोगविघ्नहतश्चैव ब्रह्माः गुरुतल्पगं स्त्रीहत्वा बालघाती च सुरपावृषलीपति मुच्यते सर्वपापेभ्यो च पठेन अत्र संशयम्। अपुत्र लभते पुत्रं धनार्थी लभते धनं विद्वार्थी लभते विद्यां मक्ष्वार्थी लभते गतिम् आपदहरत नित्यं विष्णुतोतार्थसम्पदं यदिष्टं पठते स्रोतं विष्णुपञ्जरमुत्तमं मुच्यते सर्वपापेभ्यो विष्णुलोकं स गच्छति। धेनुदानसहस्रश वाजपेयहतस्य च अश्वमेधसहस्रशं फलं प्राप्नोति मानवं सर्वकामं लभेद्वत्स। পটে নাত্র সংশয়ম। জলে বিষ্ণু স্থলে বিষ্ণু বিষ্ণু পার্বতমস্তকে জ্বালা মালা কুলে বিষ্ণু সর্ব বিষ্ণুময়ং জগৎ। ইতি শ্রী ব্রহ্মাণ্ড পুরাণে ইন্দ্রনারদ সংবাদে শ্রী বিষ্ণু পঞ্জর কবচম সম্পূর্ণম।